अशेष राष्ट्रं हि अद्य आमानयति कारगिल विजय दिवसम्। भारतीय सैन्यबलेन अद्यैव गतशताब्दे 99-ऊनविंशतितमे वर्षे पाकिस्तानीयः दुष्प्रयासो धूलिसात् कृतः आसीत्। राष्ट्रपतिना उपराष्ट्रपतिना प्रधानमन्त्रिणा हुतिङ्गताः स्मारिताः। रक्षामन्त्रिणं समेत्य प्रमुख रक्षाध्यक्षेण सैन्यत्रय प्रमुखैश्च वीरेभ्यः श्रद्धाञ्जलिः समर्पितः। कारगिल विजय दिवसावसरे रक्षामंत्री राजनाथ सिंह अवोचत् यत् भारतम् 21 वर्षपूर्वमिव अद्यापि कमपि शत्रुं सम्मुखीकर्तुं वर्तते सन्नद्धम्। तेन स्पष्टीकृतं शत्रुद्वारा आक्रमणे कृते सति पूर्णबलेन प्रदास्यते मुखभञ्जनकरं प्रत्युत्तरम्। प्रधानमंत्री नरेंद्र मोदी स्वीये मन की बात इति मासिक कार्यक्रमस्य 67तमे अंके राष्ट्रं समबोधयत्। कारगिल विजयाभियानस्य वीराः तेन स्मारिताः। आधुनिकयुद्धरीतिविषये अपि तेन सञ्चेतितम्। सैन्यबलानां मनोबलं संवर्धयितुम् अपि तेन जनाः विनिवेदिताः। प्रधानमंत्री नरेंद्र मोदी कोरोना संक्रमणं परास्तुं मुखावरणस्य सम्यक् उपयोगः पुनः स्मारितः। मुखावरण अपसारणम् अनेन असुविधां सम्मुखीकुर्वद्भ्यो जनेभ्यो प्रधानमन्त्रिणः परामर्शः। चिकित्सकान् उपचारकान् च विषये चिन्तयेयुः। प्रधानमंत्री नरेंद्र मोदी उत्सवावसरे भारते विनिर्मित वस्तूनाम् उपयोगाय जनान् विनिवेदयत्। तन्तुवायेभ्यः लाभम् अवाप्तुं भारतीय हस्तकरघा हस्तशिल्पः चेत्यनयोः उपयोगाय अपि तेन प्रार्थिताः। अभिवादे अहमस्मि नीतीश भारद्वाजः। अत्र भवतां भवतीनां च स्वागतं GD न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः। अशेषराष्ट्रम् अद्य कारगिल विजय दिवसस्य 21-वर्षपूर्तिम् आमानयति। गतशताब्दस्य 99तमे वर्षे भारतीयसैन्यबलं पाकिस्तानाय मुखभञ्जनकरं प्रत्युत्तरं प्रदाय विजयम् अवाप्तवत्। भारतीय सैन्यबलस्य वीरसैनिकाः अभूतपूर्व उत्साहेन सह पाकिस्तानीयबलं धूलिसात् अकुर्वन्। अशेषराष्ट्रं हि अद्य कारगिल विजय दिवसं सोत्साहं परिपालयति। राष्ट्ररक्षायै हुतिङ्गतेभ्यो वीरेभ्यो अशेषराष्ट्रं कार्तज्ञं प्रकटयति। कारगिल विजय दिवसस्य 21-वर्षपूर्तौ रक्षामन्त्रिणं राजनाथसिंहं समेत्य सैन्यत्रयस्य प्रमुखैः राष्ट्रिय समरस्मारके हुतिङ्गतेभ्यो वीरेभ्यो श्रद्धाञ्जलिः समर्पितः। रक्षाराज्यमन्त्री श्रीपद नायकः प्रमुख रक्षाध्यक्षो जनरल विपिन रावतोपि उपस्थितो आसीत्। अवधेयास्पदं वर्तते यत् पाकिस्तानीय सैन्यबलस्य तत्रत्य अवैध प्रवेशार्थिनां च उद्देश्यानि धूलिसात् कृत्य भारतीय सैन्यबलं कारगिल उत्तुङ्गशिखरे भारतीयं त्रिवार्णिकं राष्ट्रध्वजम् उदतोलयत्। 27,500 वीरभटैः राष्ट्ररक्षायै स्वीयं सर्वोच्चबलिदानं समर्पितम्। अस्मिन् युद्धे भारतीयसैन्यबलं पाकिस्तानाय मुखभञ्जनकरं प्रत्युत्तरं प्रायच्छत्। कारगिल विजय दिवसस्य 21-वर्षपूर्तौ राष्ट्रपति रामनाथ कोविन्दः ट्वीट सन्देशमाध्यमेन अवोचत् यत् कारगिल विजय दिवसो अस्माकं सशस्त्रबलानां शौर्यस्य दृढसङ्कल्पाय असाधारणवीरतायाः प्रतीकभूतो वर्तते। भारतमातुः रक्षायै हुतिङ्गतेभ्यो वीरेभ्यो मम नमांसि। अशेषराष्ट्रं सर्वदैव तेषां वीराणां तत्कुटुम्बानां च प्रति कार्तज्ञभावं प्रकटयति। कारगिल विजय दिवसावसरे उपराष्ट्रपति वेंकैया नायडुः ट्वीट मुखेन अवादीत् यत् विजयाभियानस्य 21-वर्षपूर्तौ भारतीय सैन्यबलस्य शौर्यप्रति मम सादरं नमनम्। येषां साहसवीरताभ्यां कारगिल युद्धे राष्ट्ररक्षायै विजयश्रीः समर्जिता। उपराष्ट्रपतिः कारगिल युद्धे सर्वोच्च समर्पणकर्तृभ्यः वीरेभ्यः श्रद्धासुमनांसि समर्पयता समुदीरयत् यत् राष्ट्रस्य एकताखण्डतायै स्वीय सर्वोच्च बलिदानकर्तृभ्यो वीरेभ्यो तेषां पारिवारिकजनेभ्यो राष्ट्रं कार्तज्ञं प्रकटयति। कारगिल विजय दिवसस्य 21-वर्षपूर्त्यवसरे प्रधानमंत्री श्री नरेंद्र मोदी ट्वीट मुखेन अचकथत् यत् कारगिल विजय दिवसावसरे अस्माभिः स्वीय सैनिकानाम् अभूतपूर्व साहसो दृढ़संकल्पश्च स्मर्येते।
वीरभटाः नवनवत्युत्तर ऊनविंशतितमे वर्षे दृढतापूर्वकं राष्ट्रं रक्षितवन्तः। तेषां वीरता आगामी सन्तत्यै प्रेरणास्पदं सेत्स्यति। प्रधानमन्त्री अवसरे अस्मिन् एकं दृश्यश्रव्यसन्देशं प्राकाशयत्। रक्षामंत्री राजनाथ सिंह कारगिल विजय दिवसस्य 21-वर्षपूर्त्यवसरे वीरसैनिकेभ्यः स्वीय प्रणमाञ्जलिः समर्पितः। अवसरेऽस्मिन् रक्षामंत्री स्वीये सन्देशे अवोचत् यत् राष्ट्ररक्षायै अस्माकम् उत्साहो अद्यापि 21-वर्षपूर्ववत् वर्तते। पूर्वप्रधानमन्त्रिणं श्री अटल बिहारी वाजपेयिनम् उल्लेखयता तेन प्रोक्तं सः कमपि बाह्यपीडं नैव स्थापयत्। भारतम् एकम् उत्तरदायी राष्ट्रं वर्तते। भारतस्य राष्ट्ररक्षायै समुत्थापितः पदक्षेपः सर्वदैव आत्मरक्षायै भवति। सूचना प्रसारण मंत्री प्रकाश जावडेकरः ट्वीट माध्यमेन स्वीय सन्देशे अवोचत् यत् विजयाभियानान्तर्गतं वीरभटाः स्वीयं जीवनं समर्प्य पाकिस्तानं पराभूतवन्तः। राष्ट्रं सुरक्षीकृतवद्भ्यो वीरेभ्यो मदीयः श्रद्धाञ्जलिः। लद्दाखे द्रासस्थिते युद्धस्मारके अपि अद्य कारगिल विजय दिवसावसरे हुतिङ्गतेभ्यः वीरेभ्यः श्रद्धासुमनांसि समर्पितानि। प्रधानमंत्री श्री नरेंद्र मोदी अद्य प्रातः स्वीये मन की बात इति मासिक कार्यक्रमे राष्ट्रवासिभिः साकं संवादं व्यदधात्। कार्यक्रमस्य 67तमम् अङ्कं सम्बोधयता प्रधानमन्त्रिणा कोरोना संक्रमणस्य प्रभावः, जलौघस्थितिः, आत्मनिर्भर भारतं प्रति पदक्षेपाः चेति विषयाः चर्चिताः। प्रधानमन्त्री देशवासिभ्यः कारगिल विजय दिवसस्य अपि शुभकामनाः प्रायच्छत्। सैन्यबलस्य सम्मानाय तन्मनोबलं संवर्धयितुं च जनान् प्रधानमन्त्री समध्यर्थयत्। अस्माभिः सामाजिकसञ्चारमाध्यमानां समुचितोपयोगः करणीयः इति प्रधानमन्त्री अभाणीत्। युद्धः न केवलं सीम्नि युध्यते अपि तु नैके माध्यमाः तत्र महद्भूमिकाम् आपादयन्ति। प्रत्येकनागरिकेन अत्र स्वीया भूमिका अस्ति निर्धारणीया।
प्रधानमन्त्रिणा कोरोना संक्रमणस्य दुष्प्रभावं समुल्लेखयता प्रोदितं यत् दुष्प्रभावो न खलु अवसानाङ्गतः, अस्माभिः अवधानता अनुपालनीया वर्तते। प्रधानमंत्री श्री मोदी देशवासिभ्यः रक्षाबन्धनपर्वणो अग्रिमशुभकामनाः प्रायच्छत्। तेन भारतीय हथकरघा हस्तशिल्प चेत्यनयोः अधिकाधिक उपयोगाय प्रचारप्रसाराय च जनाः विनिवेदिताः सन्ति। अधुना कोविड-19 इति वैश्विक संक्रमणस्य स्थितिम् अवलोकयामः। भारते अनवरतं परिष्कारो जाजायते। अधुना प्रतिशतं 1.9% स्वास्थ्यलाभो अजायत। साम्प्रतं यावत् 67,585,800 जनाः स्वास्थ्यलाभम् अवाप्तवन्तः। सक्रियप्रकरणानि पश्यामश्चेत् 82,867,400,000 जनाः संक्रांताः सूच्यन्ते। देशे मृत्युप्रतिशतता प्रतिशतं 1.3% वर्तते। प्रियदर्शकाः, वार्तावली इति वैश्विक संस्कृत साप्ताहिक पत्रिकायाः अभिनवाङ्कस्य पुनः प्रसारणम् अद्य सायंकाले 7:30 डीडी न्यूज़ वाहिन्या विधीयते। अवलोकयामस्तावत् वार्तावलीम् इति वैश्विक घटनाजातम् अवलोकयितुम्। जीवी च षडेते दुःखभागिनः। 2017 का जो नोबेल प्राइज 3 अमेरिकन डॉक्टर्स को मिला, किस बात पे? आप आश्चर्य करेंगे। वो उन्होंने ये प्रूव किया कि शरीर के अंदर दिनचर्या के हिसाब से, डेली साइकिल के हिसाब से, और उसके बाद में ईयरली साइकिल मतलब सीजनल साइकिल मतलब हमारी दिनचर्या और ऋतुचर्या, वो उसको जानते थे, नहीं जानते थे, मालूम नहीं। अब आप सोच लीजिए 5000 साल पहले जो बातें कही गई थी वो इनको 2017 में नोबेल प्राइज वर्थ लगा। सुन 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 लड़की में क्या गुण, सुन सुन दीदी सुन, हे सुन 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 दीदी तेरे लिए। वार्तासंस्करणमेतत् सम्पद्यते। अधुना अभिनववार्ताभिः सह पुनरुपस्थास्यामः। भूयात् तावत् मङ्गलम्।